ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच तथा च भद्रश्रवा नाम धर्मसुतस्तत्कुलपतयः पुरुषा भद्राश्ववर्षे साक्षाद्भगवतो वासुदेवस्य प्रियान्तनुं धर्ममयीं हयशीर्षाभिधानां परमेण समाधिना सन्निधाप्येदम् अभिगृणन्त उपधावन्ति। भद्रश्रवस ऊचुः ॐ नमो भगवते धर्मायात्मविशोधनाय नम इति। अहो विचित्रं भगवद्विचेष्टितं घ्नन्तं जनोऽयं हि मिषन्न पश्यति। ध्यायन्न सद्यर्हि विकर्म सेवितुं निर्हृत्य पुत्रं पितरं जिजीविषति। वदन्ति विश्वं कवयस्मनश्वरं पश्यन्ति चाध्यात्मविदो विपश्चितः। तथापि मुह्यन्ति तवाजमायया सुविस्मितं कृत्यमजं नतोऽस्मितम्। विश्वोद्भवस्थाननिरोधकर्म ते ह्यकर्तुरङ्गीकृतमप्यपावृतः। युक्तं न चित्रं त्वयि कार्यकारणे सर्वात्मनि व्यतिरिक्ते च वस्तुतः। वेदान् युगान्ते तमसा तिरस्कृतान् रसातलाद्यो नृतुरङ्गविग्रहः। प्रत्याददे कवयेऽभियाचते तस्मै नमस्ते विदधे हिताय इति। हरिवर्षे चापि भगवान् नरहरिरूपेणास्ते तद्रूपग्रहणनिमित्तमुत्तरत्राभिधास्ये। तद्दयितं रूपं महापुरुषगुणभाजनो महाभागवतो दैत्यदानवकुलतीर्थीकरणशीलाचरितः। प्रह्लादो व्यवधानानन्यभक्तियोगेन सह तद्वर्षपुरुषैरुपास्ते इदं चोदाहरति। ॐ नमो भगवते नरसिंहाय नमस्तेजस्तेजसे आविराविर्भव वज्रनख वज्रदंष्ट्र कर्माशयान् रन्धय रन्धय तमोग्रसग्रस ॐ स्वाहा। अभयमभयमात्मनि भूयिष्ठा ॐ क्षौं। स्वस्त्यस्तु विश्वस्य खलप्रसीदतां ध्यायन्तु भूतानि शिवं मिथो धिया। मनश्च भद्रं भजता दधोक्षजे आवेश्यतान्नो मतिरप्यहैतुकी। मागारदारात्मजवित्तबन्धुषु सङ्गो यदि स्याद्भगवत्प्रियेषु नः। यः प्राणवृत्त्या परितुष्टात्मवान् सिद्ध्यत्यदूरान्न तथेन्द्रियप्रियः। यत्सङ्गलब्धं निजवीर्यवैभवं तीर्थं मुहुः संस्पृशतां हि मानसम्। हरत्यजोऽन्तःश्रुतिभिर्गतोऽङ्गजं को वै न सेवेत मुकुन्दविक्रमम्। यस्यास्ति भक्तिर्भगवत्यकिञ्चना सर्वैर्गुणैस्तत्र समासते सुराः। हराभक्तस्य कुतो महद्गुणा मनोरथेनासति धावतो बहिः। हरिर्हि साक्षाद्भगवान् शरीरिणामात्मा झषाणामिव तोयमीप्सितम्। हित्वा महांस्तं यदि सज्जते गृहे तदा महत्त्वं वयसा दम्पतीनाम्। तस्माद्रजो रागविषादमन्युमानस्पृहा भयदैन्याधिमूलम्। हित्वा गृहं संसृतिचक्रवालं नृसिंहपादं भजता कुतो भयमिति। केतुमालेऽपि भगवान् कामदेवस्वरूपेण लक्ष्म्याः प्रियचिकीर्षया। प्रजापतेर्दुहितॄणां पुत्राणां तद्वर्षपतीनां पुरुषायुषाहोरात्रपरिसङ्ख्यानानां यासां गर्भा महापुरुषमहास्त्रतेजसोद्वेजितमनसां
विध्वस्ताव्यसवः संवत्सरान्ते विनिपतन्ति अतीव सुललितगतिविलासविलसितरुचिरहासलेशावलोकलीलया किञ्चिदुत्तम्भितसुन्दरभ्रूमण्डलसुभगवदनारविन्दश्रिया रमां रमयन्निन्द्रियाणि रमयते तद्भगवतो मायामयं रूपं परमसमाधियोगेन रमादेवी संवत्सरस्य रात्रिषु प्रजापतेः दुहितृभिरुपेताः च तद्भर्तृभिरुपास्ते इदं चोदाहरति। ॐ ह्रां ह्रीं ह्रूं ॐ नमो भगवते हृषीकेशाय सर्वगुणविशेषैर्विलक्षितात्मने आकूतीनां चित्तीनां चेतसां विशेषाणां चाधिपतये षोडशकलाय छन्दोमयायान्नमयायामृतमयाय सर्वमयाय सहसे वोजसे बलाय कान्ताय कामाय नमस्ते उभयत्र भूयात्। स्त्रियो व्रतैस्त्वा हृषिकेश्वरं स्वतो ह्याराध्यलोके पतिमाशासतेऽन्यं तासान्नते वै परिपान्त्यपत्यं प्रियं धनायोंषि स्वतन्त्राः स वै पतिः स्यादकुतो भयस्वयं समन्ततः पाति भयातुरञ्जनं स एक एवेतरथामिथो भयं नैवात्मलाभादधिमन्यते परम् या तस्य ते पादसरोरुहार्हणं निकामयेत् साखिलकामलम्पटा तदेव रासीप्सितमीप्सितोऽर्चितो यद्भग्नयाज्ञा भगवन् प्रतप्यते मत्प्राप्तये जेषसुरासुरादयस्तप्यन्त उग्रन्तव ऐन्द्रिये धियः ऋते भवत्पादपरायणान्नमां विन्दन्त्यहं त्वद्धृतया यतोजिता सत्त्वं ममाप्यच्युतशीर्ष्णिवन्दितं कराम्बुजं यत्त्वदधायि सात्वतां बिभर्षि मां लक्ष्मवरेण्यमायया क ईश्वरस्येहि तमोहितुं विभुरिति। रम्यके च भगवतः प्रियतमं मात्स्यमवताररूपं तद्वर्षपुरुषस्य मनोः प्राक्प्रदर्शितं स इदानीमपि महता भक्तियोगेनाराधयतीदं चोदाहरति। ॐ नमो भगवते मुख्यतमाय नमः सत्त्वाय प्राणाय ऊजसे सहसे बलाय महामत्स्याय नम इति। अन्तर्बहिश्चाखिललोकपालकैरदृष्टरूपो विचरस्युरुस्वनः स ईश्वरस्त्वं य इदं वशेन यन्नाम्ना यथा दारुमयीन्नरस्त्रियं यं लोकपालाः किल मत्सरज्वरा हित्वा यतन्तोऽपि पृथक् समेत्य च पातुन्न शेकुर्द्विपदश्चतुष्पदः सरीसृपं स्थाणु यदत्र दृश्यते भवान् युगान्तार्णवूर्मिमालिनि क्षोणीमिमामोषधिवीरुधां निधिं मया सहोरुक्रमतेजवोजसा तस्मै जगत्प्राणगणात्मने नम इति। हिरण्मयेऽपि भगवान् निवसति कूर्मतनुं बिभ्राणस्तस्य तत्प्रियतमां तनुमर्यमा सह वर्षपुरुषैः पितृगणाधिपतिरुपधावति मन्त्रमिमं चानुजपति। ॐ नमो भगवते अकोपाराय सर्वसत्त्वगुणविशेषाणायानुपलक्षितस्थानाय नमो वर्ष्मणे नमो भूम्ने नमो नमोऽवस्थानाय नमस्ते। यद्रूपमेदन्निजमाययार्पितमर्थस्वरूपं बहुरूपरूपितं सङ्ख्यानयस्यास्त्ययथोपलम्भनात् तस्मै नमस्ते व्यपदेशरूपिणे। जरायुजं स्वेदजमण्डजोद्भिदं चराचरं देवर्षिपितृभूतमैन्द्रियम् जौःखं क्षितिश्शैलसरित्समुद्रद्वीपग्रहर्क्षेत्यभिधेय एकः यस्मिन्नसङ्ख्येयविशेषनामरूपाकृतौ कविभिः कल्पितेयं
संख्यायया तत्त्वदृशापनीयते तस्मै नमः सांख्यनिदर्शनाय ते इति। उत्तरेषु च कुरुषु भगवान् यज्ञपुरुषः कृतवराहरूप आस्ते तन्तु देवी हैषा भोः सह कुरुभिरस्खलितभक्तियोगेनोपधावति इमाञ्च परमामुपनिषदमावर्तयति। ॐ नमो भगवते मन्त्रतत्त्वलिङ्गाय यज्ञक्रतवे महाध्वरावयवाय महापुरुषाय नमः कर्मशुक्लाय त्रियुगाय नमस्ते। यस्य स्वरूपं कवयो विपश्चितो गुणेषु दारुष्विभजातवेदसं मथ्नन्ति मथ्ना मनसा दिदृक्षवो गूढं क्रियार्थैर्नम ईरितात्मने। द्रव्यक्रिया हेत्वजनेशकर्तृभिर्मायागुणैर्वस्तुनिरीक्षितात्मने अन्वीक्षयाङ्गातिशयात्मबुद्धिभिर्निरस्तमायाकृतये नमो नमः। करोति विश्वस्थितिसंयमोदयं यस्येप्सितं नेप्सितमीक्षितुर्गुणैः माया यथा यो भ्रमते तदाश्रयं ग्राम्णो नमस्ते गुणकर्मसाक्षिणे। प्रमथ्यदैत्यं प्रतिवारणं हृधेयो मां रसाया जगदादिसूकरः कृत्वाग्रदंष्ट्रे निरगादुदन्वतः क्रीडन्निवेभ प्रणतास्मितं विभुमिति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे भुवनकोशवर्णनं नामाष्टादशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।